प्रधानमंत्री नरेंद्र मोदी अद्य महाराष्ट्र गोवा राज्ययोः यात्रां कुर्यात्। महाराष्ट्रे विविध परियोजनानाम् उद्घाटनं विदध्यात्। प्रधानमंत्री शिरडी मंदिरे पूजनादिकं समेत्य तत्र दर्शनपङ्क्तिपरिसरमपि समुद्घाटयेत्। प्रधानमंत्री गोवा राज्ये राष्ट्रीय क्रीडा योजनस्य उद्घाटनं कुर्यात्। अद्य अत्रत्यासु क्रीडासु 43 प्रतियोगितासु 10,000-अधिकाः क्रीडकाः भागं गृह्णन्ति। क्रीडायोजनमेतत् अद्य प्रभृति नवंबर मासस्य 9 दिनाङ्कं यावत् जायेत। लोकसभायाः नैतिकता समितिः अद्य महुआ मोइत्रा प्रकरणम् आश्रित्य वादश्रवणं कुर्यात्। भाजपा सांसदः निशिकान्त दुबे इत्यसौ अपि समितेः समक्षम् उपस्थितः स्यात्। तृणमूल कांग्रेस दलस्य सांसदपदासीना महुआ मोइत्रा इत्यसौ प्रश्नार्थं धनादानाय अस्ति आरोपिता। इस्राएल हमास इत्येतयोः मध्ये निरन्तरं संघर्षः जायमानः एव। इस्राएलदेशस्य प्रधानमन्त्रिणा नेतन्याहू इत्येतेन उक्तं यत् अस्मदीया सेना गाजा क्षेत्रे धरागताक्रमणस्य सज्जतां कुर्वती अस्ति। अपरत्र अरबदेशाः युद्धविरामार्थम् आग्रहं कुर्वन्ति। क्रीडावार्तासु चीनदेशे जायमानासु एशियन पैरा गेम्स इत्यासु क्रीडासु भारतीय क्रीडकानां भद्रतर प्रदर्शनम्। 15 स्वर्णपदकानि समेत्य 64 पदकानि भारतीयदलेन आप्तानि। अद्य तावत् एथलेटिक्स्, शूटिंग, बैडमिण्टन् इत्येतासु क्रीडासु पदकविजयस्य भारतीया संभावना। अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य इंग्लैंड दलं श्रीलंका दलस्य कुर्यात् सामुख्यम्। विश्वचषक प्रतियोगितायाम् उपान्त्यचक्रं यावत् गन्तुं स्वकीयाम् आशां दृढां कर्तुं तत्परं स्यात् अद्य इंग्लैंड दलम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य महाराष्ट्रं गोवा राज्यं प्रति च गच्छेत्। प्रधानमंत्री महाराष्ट्रस्य अहमदनगर जनपदस्य शिरडीस्थस्य साईबाबा समाधिमन्दिरस्य दर्शनं पूजनं च कुर्यात्। सः मन्दिरे नूतनस्य दर्शनपङ्क्तिपरस्य परिसरस्य उद्घाटनमपि तत्र कुर्यात्। प्रधानमंत्री नीलवण्डे जलबन्धस्य जलपूजनं कृत्वा जलबन्धस्य एकं प्रणालजालमपि राष्ट्राय समर्पयेत्। प्रधानमंत्री शिरडीनगरे सार्वजनिककार्यक्रमे अपि भागं गृह्णीयात्, यत्र सः स्वास्थ्य, रेलमार्ग, तैलेत्यादिषु क्षेत्रेषु प्रायः 75 कोटि रूप्यकाणाम् अनेक विकासपरियोजनानाम् उद्घाटनम्, आधारशिलास्थापनं च विदध्यात्। प्रधानमंत्री नरेंद्र मोदी एतत् समेत्य गोवा राज्ये 37 संख्याकायाः राष्ट्रीय क्रीडायाः उद्घाटनमपि कुर्यात्। उद्घाटनसमारोहः मडगांव स्थिते पंडित जवाहरलाल नेहरू क्रीडा प्रांगणे आयोज्यते। क्रीडासु भागं गृह्णन्तः क्रीडकाः अपि प्रधानमन्त्रिणः नरेंद्र मोदिनः सम्बोधनं साक्षात् श्रोतुं सन्नद्धाः सन्ति। ध्यातव्यमस्ति यत् गोवा राज्ये प्रथमवारं राष्ट्रीयक्रीडायाः आयोजनं विधीयमानमस्ति। एतस्मिन् क्रमे राष्ट्रीयक्रीडासमायोजने बह्व्यः क्रीडाः तत्र संयोजिताः सन्ति। सप्तत्रिंशत् संख्याक राष्ट्रीय क्रीडा योजनार्थं गोवा राज्यं पूर्णतः सज्जमस्ति। एतत् राज्यं प्रथमवारम् एताः क्रीडाः आयोजयितुं संसिद्धम्। एतस्मिन् क्रमे एतासु क्रीडासु बह्व्यः नूतनाः क्रीडाः अपि समाविष्टाः भवेयुः, याः अक्टोबर मासस्य 26 दिनाङ्कतः अर्थात् अद्य प्रभृति नवंबर मासस्य 9 दिनाङ्कं यावत् आयोजिताः भवेयुः। प्रधानमंत्री नरेंद्र मोदी राष्ट्रीय क्रीडा योजनस्य एतस्य उद्घाटनम् अद्य कुर्यात्। एतस्मिन् क्रमे मल्लखम्ब, कलारीयपट्टु, गतका इत्याद्याः 43 क्रीडाः आयोजिताः भवेयुः। ध्यातव्यमस्ति यत् लगोरी, योगः च राष्ट्रीयक्रीडायोजने योजितौ स्तः। एतासु क्रीडासु आहत्य 10,000-अधिकक्रीडकाः भागं गृह्णन्ति इति विशेषः। अयोध्यायां श्रीरामविग्रहम् आलक्ष्य प्राणप्रतिष्ठाकार्यक्रमाय दिनाङ्कः निर्धारितः अस्ति। जनवरी मासस्य 22 दिनाङ्के मर्यादापुरुषोत्तमः श्रीरामः अभिनवमन्दिरस्य गर्भगृहे सश्रद्धं धार्मिकानुष्ठानपूर्वकं विराजमानः भवेत्।
अत्र अवसरे स्वयं प्रधानमन्त्री नरेन्द्रमोदी समुपस्थितः स्यात्। एतस्मिन् विषये श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य महासचिवः चम्पतराय इत्यसौ विज्ञापितवान्। महासचिवः चम्पतराय इत्यसौ ह्यः राममन्दिरनिर्माणसमितेः अध्यक्षं नृपेन्द्रमिश्रं, न्यासस्य अध्यक्षम् अथ अन्यपदाधिकारिणः समेत्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिलितवान्। अथ एतस्मिन् प्राणप्रतिष्ठापरे कार्यक्रमविशेषे प्रधानमन्त्रिवर्यं निमन्त्रितवान्। श्री राम जन्मभूमि तीर्थ क्षेत्र इसके ट्रस्टी माननीय प्रधानमंत्री जी से मिलने गए थे। हमने उन्हें अयोध्या 22 जनवरी 2024 को पधार कर नए बन रहे मंदिर के गर्भगृह में भगवान राम के नूतन विग्रह की प्राण प्रतिष्ठा अपने करकमलों से करने का निवेदन किया। प्रसन्नता की बात है, प्रधानमंत्री जी ने हमारा निवेदन स्वीकार किया। वे प्राण प्रतिष्ठा के अवसर पर अयोध्या में उपस्थित रहेंगे। प्राण प्रतिष्ठा 22 जनवरी 2024 ये अब निश्चित हो गई है। प्रधानमंत्री नरेन्द्र मोदी अपि एतस्मिन् विषये एक्स इत्याख्ये सामाजिकान्तर्जालपटले सूचितवान्। तेन तत्र लिखितं, जय सियाराम, अद्य बहुभावैः आप्लावितः अहं साम्प्रतमेव श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य पदाधिकारिणः मां मदीये निवासस्थाने मेलनाय आगताः आसन्। ते मां श्रीराममन्दिरे प्राणप्रतिष्ठायाः अवसरविशेषे अयोध्यां प्रति आगन्तुं निमन्त्रितवन्तः। अहम् आत्मानं बहु धन्यं मन्यमानः। एतत् मम सौभाग्यमेव यत् अहं स्वीये जीवनकाले एतस्य ऐतिहासिकावसरस्य साक्षित्वं भजिष्यामि इति। तृणमूल कांग्रेस दलस्य सांसदपदासीनां महुआ मोइत्रा इत्येतां विरुध्य प्रश्नान् आश्रित्य धनशोधनप्रकरणे अद्य लोकसभायां नैतिकसमितिः वादश्रवणं कुर्यात्। समित्या भाजपादलस्य सांसदं निशिकान्त दुबे इत्येतमपि उपस्थातुं निर्देशः प्रदत्तः अस्ति। दुबे महुआ इत्येताम् आरोपितवान् आसीत्। लोकसभायाः उपसचिवः बालागुरुः अक्टोबर् मासस्य 18 दिनाङ्के निशिकान्त दुबे इत्यस्मै वृत्तं ख्यापयितुं सूचनां दत्तवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य आरभ्य कर्णाटक-तमिलनाडुराज्ययोः दिवसद्वयीययात्रायाम् अस्ति। राष्ट्रपतिः कर्णाटकस्य बेङ्गलूरुनगरे भारतीयप्रबन्धनसंस्थानस्य स्वर्णजयन्ती समारोहस्य स्थापनासप्ताहम् उद्घाटयिष्यति। राष्ट्रपतिः महिलोद्यमिभिः भारतीयप्रबन्धनसंस्थानस्य बेङ्गलूरुनगरे NS राघवन् सेण्टर् फार् एण्टर्प्रेन्योरियल् लर्निङ्ग् इत्यस्य अधिकारिभिः सह अपि संवादं करिष्यति। राष्ट्रपतिः श्वः तमिलनाडुराज्यस्य चेन्नैनगरे भारतीय सामुद्रिकविश्वविद्यालयस्य 8मे दीक्षान्तसमारोहे अपि भागग्रहणं करिष्यति। प्रधानमन्त्रिणः अध्यक्षतायां मन्त्रिमण्डलीयोपवेशने अनेके महत्त्वपूर्णनिर्णयाः गृहीताः। निर्णयान् एतानालक्ष्य केन्द्रीयसूचनाप्रसारणमन्त्रिणा अनुरागसिंहठाकुरेण पत्रकारवार्ता अकारिता। तेन तत्र उक्तं यत् पुनः एकवारं कृषकाणां हिते प्रशासनं महत्त्वपूर्णनिर्णयान् स्वीकरोति, यस्मिन् पोषणतत्त्वसम्बद्धमूल्यापचितिः अपि सम्मिलिता अस्ति। आगामी रबी सीजन जो हमारा 2023-24 का है, उसके लिए नाइट्रोजन के लिए 47.2 रुपये प्रति किलो, फॉस्फोरस के लिए 20.82 रुपये प्रति किलो और पोटाश के लिए 2.38 रुपये प्रति किलो और सल्फर के लिए 1.89 रुपये प्रति किलो 1.89 रुपीज़ प्रति किलो सब्सिडी प्रदान की जाएगी। और इसके लिए NBS पर कुल 22,303 करोड़ रुपए का व्यय अनुमानित है। केन्द्रीय मंत्री जितेन्द्र सिंह स्वच्छता 3.0 इत्याख्यं विशेषाभियानं पत्रकारवार्तां सम्बोधितवान्। तेन उक्तं यत् स्वच्छतादिविषये जनेषु जागरूकतावर्धनं जायते। केन्द्रीयमन्त्री उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी महिलाभ्यः सुविधाः, स्वास्थ्यं, सम्मानं च प्रदत्तवान् इति। सुविधा, स्वास्थ्य और सम्मान, तीनों चीज़ें एक साथ महिलाओं को देने का कार्य
प्रधानमंत्री के आह्वान से हुआ। सुविधा भी थी, सम्मान भी था और स्वास्थ्य, बिकॉज मैनी ऑफ particularly the girl children refrained from going to school, or the parents forbidden them because the lack of toilet facility, which led to number of infections, etc. भारतं कतिभ्यः श्रेणिभ्यः कैनेडा देशे पारगमनपत्रपरां वीजा सेवां पुनः अद्य प्रभृति आरभते। एताः श्रेण्यः सन्ति प्रवेशपरा वीजा सेवा, व्यावसायिकी वीजा सेवा, चिकित्सकीय वीजा सेवा, उपवेशनपरा वीजा सेवा इति। कैनेडा इत्यस्य ओटावा क्षेत्रे भारतीयोच्चायुक्तः उक्तवान् यत् अयं निर्णयः सुरक्षास्थितेः समीक्षानन्तरं स्वीकृतः अस्ति। ओटावा इत्यत्र भारतीयोच्चायुक्तेन टोरंटो वैंकूवर क्षेत्रयोः भारतस्य महावाणिज्यदूतावासाभ्यां सुरक्षादृष्ट्या वीजा सेवाः अस्थायीरूपेण निलम्बिताः आसन्। इस्राएल हमास इत्येतयोः मध्ये संघर्षः अनवरतं वर्धमानः अस्ति। इस्राएलदेशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यसौ हमास इत्येतेन सह संघर्षः स्वीयास्तित्वस्य संघर्षत्वेन उक्तवान्। तेन उक्तं यत् अस्माकं लक्ष्यं हमास सैन्यं शासनक्षमतां च पूर्णतया विनाशस्य अस्ति। सममेव तेन पुनः गाजा क्षेत्रात् नागरिकान् गन्तुमुक्तं। तेन आश्वस्तं यत् सः तान् सर्वान् जनान् गृहं प्रापयितुं सर्वसम्भवप्रयासान् करोति, ये जनाः हमास इत्येतेन बन्दीकृताः आसन्। किर्गिस्तानस्य बिश्केक इत्यत्र शंघाई सहयोग संघटनस्य प्रमुखाणाम् उपवेशनं जायते, यस्मिन् विदेशमन्त्री डॉक्टर एस जयशंकरः भारतस्य प्रतिनिधित्वं करोति। तत्र विदेशमन्त्री डॉक्टर एस जयशंकरः किर्गिस्तानस्य राष्ट्रपतिना सादिर झापारोव इत्येतेन सह मिलितवान्। डॉक्टर एस जयशंकरः किर्गिस्तानस्य स्वीय समकक्षेण जीनबेक कुलुबायेव इत्येतेन सह अपि सम्मिलितवान्। व्यापार, स्वास्थ्य, शिक्षादि विषये अपि तेन सह सम्मिल्य चर्चा विहिता। अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य इंग्लैंड दलं श्रीलंका दलस्य सामुख्यं कुर्यात्। विश्वचषक प्रतियोगितायाम् उपान्त्यचक्रं यावत् गन्तुं स्वकीयाम् आशां दृढां कर्तुं तत्परं स्यात् अद्य इंग्लैंड दलम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।